ॐ नमो गुरवे वासुदेवाय पदप्रणतवत्सलो जयति वासुदेवो यतिः। ॐ नमो गुरवे वासुदेवाय पदप्रणतवत्सलो जयति वासुदेवो यतिः। ॐ नमो गुरवे वासुदेवाय पदप्रणतवत्सलो जयति वासुदेवो यतिः। जय गुरुदेव दत्ता। नमो गुरवे वासुदेवाय। अथ श्रीवासुदेवनामसुधा स्तोत्रम्। मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले डमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे विधीशहरिरूपममुं हि दत्तम्। काषायवाससमजं कमलाक्षमेकं मालाकमण्डलुधरं रमणीयलीलं गोष्वनक्रीडनपरं निगमान्तकेलिं देवत्रयात्मकमहं सततं नतोऽस्मि। वासुदेवयशः क्वेदं बुद्धेः क्वेयं ममाल्पता मेरून्मूलनमङ्गुल्या ह्यारभे मोहतो ध्रुवम्। शेषोऽपि भग्नतां यायात् का कथा मर्त्यजन्मनः तथापि वाक्तमोहृत्यै कुर्वे साहसमीदृशम्। माणग्रामे जनिर्यस्य टेम्बे नाम्नि सुवंशके अत्रिगोत्रत्र्यधीशात्मन् वासुदेव नमोऽस्तु ते। गणेशो यत्पिता साधुर्माता साध्वी पतिव्रता रमाबायीति विख्याता वासुदेव नमोऽस्तु ते। छत्रोपानतिरस्कारात् बाल्येऽपि व्रतगौरवात् तपःसिद्धिः स्वयं नेमे वासुदेव नमोऽस्तु ते। वर्णाश्रमक्रमेणैव लीलाविग्रहवान् प्रभुः धर्मसंस्थां चकारार्ये वासुदेव नमोऽस्तु ते। आश्रमादाश्रमं गच्छल्लोकशिक्षणकाङ्क्षया पादचारेण बभ्राम वासुदेव नमोऽस्तु ते। पुनन्नाबालवृद्धं च आसेतु नगराजकम् उपसन्नाननुगृह्णन् वासुदेव नमोऽस्तु ते। अनेके लेभिरे मुक्तिं भक्तिं चान्ये तथैव च दर्शनात् सेवया यस्य वासुदेव नमोऽस्तु ते। योगादिसिद्धिप्राकट्यं बाल्यादेव चकारयः दुर्गतानां ददौ मुक्तिं वासुदेव नमोऽस्तु ते। दुदोह दृष्टां गां शीघ्रं मन्त्रयोगेन शैशवे उन्मत्तां विनतां चक्रे वासुदेव नमोऽस्तु ते। यत्पादकञ्च तीर्थेन कुष्ठाद्यार्तिः क्षतिं गता अनेकेषां च स्त्रीपुंसां वासुदेव नमोऽस्तु ते। वृक्षे देव त्वमानाय्य दिवाकरमशिक्षयत् कुलधर्मादरणं न्यो। वासुदेव नमोऽस्तु ते। अनेकान्नास्तिकानाशु श्रद्धायुक्तांश्च कारयः। कौतुकं विविधं कुर्वन् वासुदेव नमोऽस्तु ते। मूर्तिदं स्वर्णकारं यो मोचयद्राजरोषतः। सद्धर्मे प्रेरयामास वासुदेव नमोऽस्तु ते। शूद्रं विठ्ठलनामानं कुष्ठमुक्तं चकारयः। स्नानपूजादियोगेन वासुदेव नमोऽस्तु ते। प्रेतं मातुलपक्षस्य सार्धाब्दवयसं सुतं दृङ्मात्रेणाजीवयद्यो वासुदेव नमोऽस्तु ते। सिद्धोपासनयोगेन भक्तिमार्गे प्रयत्नतः अनेकान् प्रेरयामास वासुदेव नमोऽस्तु ते। तत्त्वज्ञानमुपादिश्य पत्नीं मातरमेव च उद्धार त्वनेकान्यान् वासुदेव नमोऽस्तु ते। गोदातीरे दधारादौ यतिदीक्षां सुमङ्गलां दण्डमुज्जयिनी क्षेत्रे वासुदेव नमोऽस्तु ते। अनिरुद्धसुशिष्याद्यो नारायणमुने स्वयं दत्तदेवाज्ञया प्राज्ञो वासुदेव नमोऽस्तु ते। माधुकरं समाहृत्य क्षुद्रोगस्य निवारणं यश्चकाराज्ञशिक्षार्थं वासुदेव नमोऽस्तु ते। केशवं धार्मिकं चक्रे षट्कर्मपरिशिक्षणात् तदैवान्नं जहारास्माद् वासुदेव नमोऽस्तु ते। अपस्माराकुलं विप्रं पिच्छोरास्थं च भास्करं चक्रे पिशाचतो मुक्तं वासुदेव नमोऽस्तु ते। बालवेषं प्रभुं स्वाङ्के धृत्वा क्रीडां चकारयः। नरसीग्रामे नदीतीरे वासुदेव नमोऽस्तु ते। भाष्यादिश्रावयामास भाविकाञ्जाल्वणे च यः दासबोधरहस्यं च वासुदेव नमोऽस्तु ते। बलवन्तं सिषेवेयः सेवाभक्तिं च दर्शयन् लघुत्वं साधुतामूलं वासुदेव नमोऽस्तु ते। ब्रह्मावर्तं परित्यज्य नर्मदामाजगामयः माहात्म्यं वर्धयंस्तिष्ये वासुदेव नमोऽस्तु ते। पादपीडां समुत्पेक्ष्य नर्मदा स्वयमेव यं दुःखमुक्तं चकाराशु वासुदेव नमोऽस्तु ते। पञ्चमी व्रतयोगेन तीर्थे च तिलकेश्वरे मणिविप्रे ददौ पुत्रं वासुदेव नमोऽस्तु ते। अग्न्यगाण्डाद्विजायादाद्योगसिद्धिं त्वनेकशः सेवया परमं तुष्टो वासुदेव नमोऽस्तु ते। विष्णुं श्मशानवैराग्य युक्तं बोधेन यस्थिरं चकार निमिषार्धेन वासुदेव नमोऽस्तु ते। सीतारामाय स्वभ्रात्रे। गायत्री व्रततो ददौ ब्रह्मावर्ते परां सिद्धिं वासुदेव नमोऽस्तु ते। नारायणाय यो दण्डं वाडीस्थाय ददौ परः दत्ताज्ञया नृसिंहाय वासुदेव नमोऽस्तु ते। कवित्वादिं परां सिद्धिं दत्त्वा चक्रे तमग्रगं योगानन्दं परं चापि वासुदेव नमोऽस्तु ते। बहूनामग्रगावेतौ शीतार्कावुडुपङ्कले भवाकाशे सुभास्वन्तं वासुदेव नमोऽस्तु ते। कौठागुलन्दग्रामस्थे वन्ध्या भार्ये सुतं ददौ कन्यां तात्याह्वये चान्त्ये वासुदेव नमोऽस्तु ते। श्रीपादं नरसिंहं च वासुदेवाख्यमव्ययं तिष्ये तारकमालोक्य वासुदेव नमोऽस्तु ते। करुणात्रिपदेनैव ह्युग्रं दत्तं च सान्त्वयन् वाडीस्थान्मोचयामास वासुदेव नमोऽस्तु ते। ब्रह्मावर्ते कुशोबाख्यं पूर्वप्रारब्धयोगतः रोगान्मुक्तं चकाराशु वासुदेव नमोऽस्तु ते। तारकामठमापन्नः स्वयं स्वामि सुपूजितः दत्ताज्ञया गमद्दूरं वासुदेव नमोऽस्तु ते। नर्मदातीरमागत्य बडवाया सुक्षेत्रके चातुर्मास्यं चकारारं वासुदेव नमोऽस्तु ते। नानाशास्त्रिणमालोक्य महामारी परिप्लुतं दर्शनात् स्वस्थतां निन्ये वासुदेव नमोऽस्तु ते। पर्जन्यं वारयामास पादपां सुप्रभावतः दुःस्थस्त्रीभावमालोक्य वासुदेव नमोऽस्तु ते। रूपत्रयं समाधृत्य भिक्षादिकार्यकृन्महान् सर्वं ब्रह्मेति यो वेद वासुदेव नमोऽस्तु ते। स्त्रीर्वैश्याश्च तथा शूद्रान् महाशूद्रानपि क्वचित् तारयामास वै प्राज्ञो वासुदेव नमोऽस्तु ते। दुर्वृत्तान् पूजकान् दृष्ट्वा अज्ञबोधाय वै मुदा सिषेवे दत्तशिक्षां यो वासुदेव नमोऽस्तु ते। प्राकृते प्रीतिमुत्पाद्य देवभाषामदापहृत् ब्रह्मरक्षो मुमोचाशु वासुदेव नमोऽस्तु ते। बोधाद्दण्डेन वा भ्रष्टांस्त्यक्तधर्मान् मुनीश्वरः सन्मार्गगामिनश्चक्रे वासुदेव नमोऽस्तु ते। योऽधिकारभिदा ग्रन्थान् रचयित्वा सुबोधकान् उद्दधार भवे मग्नान् वासुदेव नमोऽस्तु ते। अष्टरूपकसामग्र्या त्रिसहस्रं त्वभोजयत् वैजनाथनिमित्तेन वासुदेव नमोऽस्तु ते। हेमराजवणिक्श्रेष्ठजननीं दुस्सहार्तिगां स्वङ्गां चकार दृष्ट्यैव वासुदेव नमोऽस्तु ते। चिखल्दाक्षेत्रके रम्ये त्वभ्यङ्गस्नानकारणात् प्रादर्शयत्परां लीलां वासुदेव नमोऽस्तु ते। सगुणागुणयोर्भेदस्तात्विको न कथञ्चन इतीव बोधयन् धीमान् वासुदेव नमोऽस्तु ते। ताटके वैद्यराजस्य पादपीडां सुदुर्धरां मन्त्रयोगाज्जहाराशु वासुदेव नमोऽस्तु ते। भृगुक्षेत्रस्थकल्याणद्विजपुत्ररुजं परां यन्त्रयोगालयं निन्ये वासुदेव नमोऽस्तु ते। गोठसग्रामवास्तव्यो भागिनेयो जनार्दनः पिशाचत्रासतस्त्रातो वासुदेव नमोऽस्तु ते। शिरोळवसतिस्तात्या परीक्षादोषदूषितः यन्निन्दया भवत्कुष्ठी वासुदेव नमोऽस्तु ते। जीर्णकासव्यथाक्लिष्टं ब्राह्मणीं पादतीर्थतः तञ्जावरे करोत् स्वस्थां वासुदेव नमोऽस्तु ते। आचार्यैरात्मरूपेण पूजितायात्मरूपिणे दीनो धर्त्रे मेषकेश वासुदेव नमोऽस्तु ते। मिषात्क्षौरस्य या लीलां चक्रे कृष्णातटे परां चामरत्यां महेशात्मा वासुदेव नमोऽस्तु ते। वैनगङ्गातटे रम्ये पवन्यां यश्चकारकः लीलां स्वर्ग्यां लोकहेतोर्वासुदेव नमोऽस्तु ते। वटोदरस्थमानन्दं जीर्णार्तिसारजर्जरं गाण्डाद्वारा करोत् स्वस्थं वासुदेव नमोऽस्तु ते। हावनूरे गलत्कुष्ठपीडितं शिक्षकं मुदा निन्ये स्वस्थ्यं ह्यनुष्ठानाद् वासुदेव नमोऽस्तु ते। जैनापुरे करोन्मुक्तां लिङ्गायतनरीं प्रभुः उन्मादरोगतः शीघ्रं वासुदेव नमोऽस्तु ते। पुरे कुर्वपुरे वन्ये पूर्ववृत्तमनुस्मरन् चकारलीलां देवेर्षां वासुदेव नमोऽस्तु ते। विप्रसन्तर्पणं प्रेम्णा स्वाहाकारं तथैव च चकार बहुशो यो वै वासुदेव नमोऽस्तु ते। सनावदे श्राद्धकाले पर्जन्यो वारितो यतः त्वमेवेन्द्रश्च सूर्यश्च वासुदेव नमोऽस्तु ते। मणिद्विजस्य सम्भ्रान्तः सुतो गणपतिश्च सः स्वस्थतां प्रापितः शीघ्रं वासुदेव नमोऽस्तु ते। गोदापुरे गतप्राणमाबाविप्रं त्वजीवयत् कमण्डलु जलेनैव वासुदेव नमोऽस्तु ते। मध्वविप्रेप्य दाच्छिक्षां द्वैतदंशं निवारयन् विषशान्त्या वृश्चिकस्य वासुदेव नमोऽस्तु ते। वटोदरस्थविप्रस्य सुतं नष्टं स्वदोषतः क्षमापना ददौ तूर्णं वासुदेव नमोऽस्तु ते। माणवं पाण्डुरङ्गाख्य स्वप्नदर्शनमात्रतः चकारार्यं त्वनार्याद्यो वासुदेव नमोऽस्तु ते। यत्पादपांसुना जातं गरुडेश्वरमीति हृत् भूवैकुण्ठं समाख्यातं वासुदेव नमोऽस्तु ते। कृत्वैवं बहुधा लीलां लोकदृष्ट्या दिवं ययौ भक्तानां तु सदा व्यक्तो वासुदेव नमोऽस्तु ते। यो यो यस्यां तनौ रक्तस्तामेव विदधात्यसौ भावरूपं फलं दत्ते वासुदेव नमोऽस्तु ते। देहधारी भुवि प्राप्तो यतिरूपेण चात्रिजः कलौ भक्तान् समुद्धर्तुं वासुदेव नमोऽस्तु ते। यत्सान्निध्ये निजं वैरं त्यक्त्वा वर्तन्त आदरात् व्यालव्याघ्रादिहिंस्राश्च वासुदेव नमोऽस्तु ते। शान्तौ चन्द्रः स्वयं श्रीमान् बुद्धौ धीमान् बृहस्पतिः क्षमायां पृथिवी माता वासुदेव नमोऽस्तु ते। आञ्जनेयो गतौ दाता दाने कल्पकपादपः तपे भास्वांश्चोग्ररश्मिः वासुदेव नमोऽस्तु ते। ज्ञाने शिवः स्वयं योगी गाम्भीर्ये यादसाम्पतिः पर्जन्यश्च दयायां यो वासुदेव नमोऽस्तु ते। धैर्ये मेरुर्महानद्रिस्त्यागे दत्तश्च नापरः। वीतरागभयक्रोध वासुदेव नमोऽस्तु ते। दीनदेवो महान् साधुः कलौ कल्मषहारकः। गुणातीतो गुणाध्यक्षो वासुदेव नमोऽस्तु ते। वासनाबीजनाशाय वाणीजाड्यनिवारिणे अन्तस्तमोपहन्त्रे च वासुदेव नमोऽस्तु ते। वेदान्तवनसिंहाय कामनामृगदारिणे मुक्तनक्षत्रचन्द्राय वासुदेव नमोऽस्तु ते। सद्गुणक्षेत्रपालाय पापकण्टकदाहिने रोगानलार्द्रमेघाय वासुदेव नमोऽस्तु ते। बालोन्मत्त सुवेशाय मुक्तमाला सुरोचिषे संसार कञ्चसाराय वासुदेव नमोऽस्तु ते। दरघ्रायात्तदेहाय लोकसङ्ग्रहकारणात् तापसार्च्याय वन्द्याय वासुदेव नमोऽस्तु ते। त्रेधा दुःख दवायात्मन् यातायात निवारिणे यामीरा भवराङ्गाय वासुदेव नमोऽस्तु ते। यज्ञयागादितुष्टाय योगिध्येयाय योगिराट् विद्विदुराप्रमेयात्मा वासुदेव नमोऽस्तु ते। महादेवाय गेयाय सिद्धगन्धर्वकोटिभिः हेमशङ्खाय शंस्याय वासुदेव नमोऽस्तु ते। अचिन्त्याय त्वरूपाय अक्षयायादिदर्शिने वरावरादिरूपाय वासुदेव नमोऽस्तु ते। धूतचित्ताय धर्म्याय धर्माधर्मपराय च तारतम्यव्यतीताय वासुदेव नमोऽस्तु ते। यदा याजाय यष्टव्य तापदावाय भास्वते धीमतां धीकृते ब्रह्मन् वासुदेव नमोऽस्तु ते। मकेशात्मस्वरूपाय मदाय मकरीदृशे हिमांशु कान्तवक्त्राय वासुदेव नमोऽस्तु ते। तन्मात्रादिसुदूराय तेजसे व्यक्तरूपिणे नोपस्थात्रेऽप्यन्तिकाय वासुदेव नमोऽस्तु ते। दत्तः स्वात्मात्रये तेन किमदेयं महात्मनः प्रत्युत्पन्नमते प्रेय वासुदेव नमोऽस्तु ते। चोरचाण्डालरूपाय चौर्यद्वेष्ट्रे त्वकोपिने दयादानादिशिक्षाय वासुदेव नमोऽस्तु ते। यात् प्राप्याय च यत्नेन याम्यपीडानिवारिणे रङ्गानन्दप्रदायात्मन् वासुदेव नमोऽस्तु ते। वासुदेवं परित्यज्य येन्यं हीनमुपासते गङ्गाम्बुनिर्मलं त्यक्त्वा मृगाम्बुपर्यन्ति ते। जहि वाशाधिवाचाम्ब स्वीकुरु दूरमुत्सृज तवैवाहं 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 पुनः पुनः। त्वं चेज्जहासि हे मातः कोऽन्यस्त्रातास्ति मामकः चेष्टेता बालवद्बालो माता मातैव सा पुनः। नो विद्या नो तपः क्वापि वर्तते मयि निश्चितं तवास्मीत्येव मे तोषो यन्नाशे मरणं ध्रुवम्। मास्त्वन्नं भक्षितुं मास्तु वस्त्रं वा धारणाय वै मा घोषः किं पुनर्गेहं स्तेस्त्वेकं स्मरणं परम्। नो काङ्क्षे काव्यव्युत्पत्तिं नो वित्तं नो पुनर्यशः प्राज्यं राज्यं तृणं मन्ये त्वद्विना किं सुखं ध्रुवम्। एहि मातर्गृहाणार्भं देहि बोधस्तनं परं धेनोर्विना कृतं वत्सं धिक् कथं सुखमाप्नुयात्। मृषापि बाधते बन्धोऽयं शीघ्रं जहितं प्रभो पाहि मग्नं भवे भीम मामेवं शरणागतम्। इतीदं नाम पीयूषं रङ्गस्वान्तविनिर्गतं यः पिबेदनिशं भक्त्या वासुदेवमियाद् ध्रुवम्। इति श्रीदत्तपादारविन्दमिलिन्द ब्रह्मचारि पाण्डुरङ्गमहाराज विरचिता श्री वासुदेवनामसुधा सम्पूर्णा। ॐ नमो गुरवे वासुदेवाय। पदप्रणतवत्सलो जयति वासुदेवो यतिः।